सर्वेभ्यो नमो नमः। ऐक्यमन्त्रः। यं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति। शैवायमीशं शिव इत्यवचन् यं वैष्णवा विष्णुरेति स्तुवन्ति बुद्धस्तथारन्निति बौद्धजैनः सत्श्रीहकालेति च सिद्धसन्तः। शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः। नमो नमः।